ओम श्री साईनाथाय नमः। ओम लक्ष्मीनारायणाय नमः। ओम कृष्ण राम शिव मारुत्यादिरूपाय नमः। ओम शेषशायिने नमः। ओम गोदावरी तटशिलधिवासिने नमः। ओम भक्तहृदालयाय नमः। ओम सर्वनिर्याय नमः। ओम भूतावासाय नमः। ओम भूतभविष्यभावर्जिताय नमः। ओम कालाधिदाय नमः। ओम कालाय नमः। ओम कालकालाय नमः। ओम कालदर्पदमनाय नमः। ओम मृत्युंजयाय नमः। ओम अमर्त्याय नमः। ओम मर्त्याभयप्रदाय नमः। ओम जीवाधाराय नमः। ओम सर्वाधाराय नमः। ओम भक्तावन समर्थाय नमः। ओम भक्तावन प्रतिज्ञाय नमः। ओम अन्न वस्त्रदाय नमः। ओम आरोग्य क्षेमदाय नमः। ओम धन मांगल्य प्रदाय नमः। वृद्धि सिद्धिदाय नमः। ओम पुत्र मित्र कलत्र बंधुदाय नमः। ओम योग क्षेम वहाय नमः। ओम अपदबांधवाय नमः। ओम मार्ग बंधवे नमः। ओम मुक्ति मुक्ति स्वर्गावर्गदाय नमः। ओम प्रियाय नमः। ओम प्रीतिवर्धनाय नमः। ओम अंतर्यामिणे नमः। ओम सच्चिदात्मने नमः। ओम नित्यानंदाय नमः। ओम परम सुखदाय नमः। ओम परमेश्वराय नमः। ओम परात्पर ब्रह्मणे नमः। ओम परमात्मने नमः। ओम ज्ञान स्वरूपिणे नमः। ओम जगदपित्रे नमः। ओम भक्तानां मातृधातृपितामहाय नमः। ओम भक्ताभयप्रदाय नमः। ओम भक्तपराधीनाय नमः। ओम भक्तानुग्रहकातराय नमः। ओम शरणागतवत्सलाय नमः। ओम भक्तिशक्तिप्रदाय नमः। ओम ज्ञान वैराग्यदाय नमः। ओम प्रेम प्रदाय नमः। ओम संशय हृदय दौर्बल्य पापक्रम वासनाक्षयकराय नमः। ओम हृदय ग्रंथि भेदकाय नमः। ओम कर्मध्वंसिने नमः। ओम शुद्ध तत्वस्थिताय नमः। ओम गुणातीत गुणात्मने नमः। ओम अनंत कल्याण गुणाय नमः। ओम अमित पराक्रमाय नमः। ओम जैने नमः। ओम दुर्धर्षाक्षोभ्याय नमः। ओम अपराजिताय नमः। ओम त्रिलोकेषु अभिघातगतये नमः। ओम अशक्यरहिताय नमः। ओम सर्वशक्तिमूर्तये नमः। ओम स्वरूप सुंदराय नमः। ओम सुलोचनाय नमः। ओम बहुरूप विश्वमूर्तये नमः। ओम अरूपाव्यक्ताय नमः। ओम अचिन्त्याय नमः। ओम सूक्ष्माय नमः। ओम सर्वान्तर्यामिणे नमः। ओम मनोवागतीताय नमः। ओम प्रेममूर्तये नमः। ओम सुलभ दुर्लभाय नमः। ओम असाह्य साह्याय नमः। ओम अनाथनाथ दीनबन्धवे नमः। ओम सर्वाभारप्रदे नमः। ओम अकर्मानेक कर्म सुकर्मिणे नमः। ओम पुण्य श्रवण कीर्तनाय नमः। ओम तीर्थाय नमः। ओम वासुदेवाय नमः। ओम सदांगदये नमः। ओम सत्परायणाय नमः। ओम लोकनाथाय नमः। ओम भावनाघनाय नमः। ओम अमृताय शिवे नमः। ओम भास्कर प्रभाय नमः। ओम ब्रह्मचर्य तपश्चर्यादि सुप्रदाय नमः। ओम सत्यधर्मपरायणाय नमः। ओम सिद्धेश्वराय नमः। ओम सिद्धसंकल्पाय नमः। ओम भगवते नमः। ओम भक्तवत्सलाय नमः। ओम पुरुषोत्तमाय नमः। ओम सत्यतत्त्वबोधकाय नमः। ओम कामादिषड्वैरेधंसिने नमः। ओम अभेदानंदानुभवप्रदाय नमः। ओम समसर्वमस्समन्ताय नमः। ओम श्री दक्षिणामूर्तये नमः। ओम श्री वेंकटेश्वरणाय नमः। ओम अद्भुतानंदचर्याय नमः। ओम प्रपन्नार्तिहराय नमः। ओम संसार सर्वदुःखक्षयकराय नमः। ओम सर्वविश्वसर्वतोमुखाय नमः। ओम सर्वान्तर्बहिष्ठाय नमः। ओम सर्वमंगलकराय नमः। ओम सर्वाभीष्टप्रदाय नमः। ओम समरस सन्मार्ग स्थापनाय नमः। ओम समर्थ सद्गुरु साईनाथाय नमः। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय।